CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। अष्टमः पाठः पृष्ठसङ्ख्या 85। अत्र पृष्ठे दक्षिणभागे एकं QR कोड् अस्ति। तत्र QR कोड् मध्ये पाठसम्बद्धाम् अन्यान् सन्दर्भसामग्रीं प्राप्नुमः। अत्र त्रीणि चित्राणि सन्ति। प्रथमे चित्रे एकः शिक्षकः कक्षायाम् अस्ति। कक्षायां बहवः छात्राः अपि सन्ति। एका विशिष्टा छात्रा अपि उपविष्टा अस्ति। तस्याः समीपे यष्टिद्वयं वर्तते। एका छात्रा शिक्षकं पृच्छति, आचार्य, अद्य मम माता माम् एकां सूक्तिं पाठितवती। सत्यं वद, धर्मं चर इति। द्वितीया सा विशिष्टा बालिका वदति, आचार्य, सूक्तिः इत्युक्ते कः अभिप्रायः? शिक्षकः वदति, सूक्तिः इत्युक्ते सुन्दरं वचनं। सूक्तिषु जीवनमूल्यानि निहितानि भवन्ति। द्वितीयचित्रे एकः बालकः पृच्छति, महोदय, सूक्तयः अस्मान् सन्मार्गं प्रति नयन्ति अहमिति श्रुतवान्। शिक्षकः बोधयति, सत्यं, सूक्तयः जीवने अस्माकं मार्गदर्शनं कुर्वन्ति। संस्कृतसाहित्ये सूक्तीनां भाण्डागारः अस्ति। अपरत्र चित्रे एका छात्रा वदति, आचार्य, अस्मासु कुतूहलं वर्धते, वयम् एताः सूक्तिः पठामः। शिक्षकः वदति, न केवलं पठामः, अपि तु स्मरामः, जीवने आचरामः च। पृष्ठसङ्ख्या 86। माता भूमिः पुत्रोऽहं पृथिव्याः। पदच्छेदः माता भूमिः, पुत्रः अहं पृथिव्याः। अन्वयः भूमिः माता अस्ति, अहं पृथिव्याः पुत्रः अस्मि। भावार्थः पृथ्वी अस्मान् माता इव लालयति पालयति च, अतः भूमिः अस्माकं सर्वेषां माता अस्ति। वयं सर्वे अस्याः पृथिव्याः सन्तानाः स्मः। एषा सर्वदा पूज्या अस्ति। अत्र एकं चित्रमस्ति। चित्रे द्वौ बालकौ हस्ते पृथिव्याः ग्लोबाकृतिम् आदाय इमं पश्यन्ति। अपरा सूक्ति वर्तते, न रत्नम् अन्विष्यति मृग्यते हि तत्। पदच्छेदः न रत्नम् अन्विष्यति मृग्यते हि तत्। अन्वयः रत्नं न अन्विष्यति तत् मृग्यते हि। भावार्थः हीर्कादीनि रत्नानि ग्राहकस्य अन्वेषणं न कुर्वन्ति, अपि तु ग्राहकाः एव रत्नानाम् अन्वेषणं कुर्वन्ति। तथैव अस्मासु यदि गुणाः सन्ति तर्हि गुणज्ञाः स्वयमेव अस्मान् अन्विष्य आगच्छन्ति। पृष्ठसङ्ख्या 87। शरीरमाद्यं खलु धर्मसाधनम्। अत्र चित्राणि सन्ति। एकस्मिन् चित्रे एका बालिका स्वपिति सा निद्रायां मग्ना अस्ति। अपरत्र चित्रे बालिका व्यायामं करोति। अपरत्र चित्रे बालिका फलानि खादति, आसन्दे उपविष्टा अस्ति। अपरत्र चित्रे सा बालिका आसन्दिकायाम् उपविश्य पुस्तकं लघुदीपप्रकाशे पठति। अपरत्र चित्रे च बालिका क्रीडाङ्गणे कन्दुकेन सह क्रीडति। पदच्छेदः शरीरम् आद्यं खलु धर्मसाधनम्। अन्वयः शरीरं खलु आद्यं धर्मसाधनम्। भावार्थः यदि अस्माकं शरीरं स्वस्थमस्ति तर्हि वयं स्वकर्तव्यस्य पालनं कर्तुं शक्नुमः। अतः अस्माभिः स्वशरीरस्य रक्षा सर्वथा करणीया, यतः शरीरमेव धर्मपालनस्य प्रथमं स्थानम् अस्ति। क्षणशः कणशश्चैव विद्याम् अर्थं च साधयेत्। पदच्छेदः क्षणशः कणशः च एव विद्याम् अर्थं च साधयेत्। अन्वयः क्षणशः एव विद्यां कणशः एव अर्थं च साधयेत्। भावार्थः ज्ञानं प्राप्तुं समयस्य निरन्तरम् उपयोगः करणीयः। एकस्यापि क्षणस्य नाशः न करणीयः। एवम् एव यदि
कोऽपि धनस्य सङ्ग्रहं कर्तुम् इच्छति तर्हि रूप्यकस्य सङ्ग्रहणं कुर्यात्। क्षणत्यागे कुतो विद्या, कणत्यागे कुतो धनम्। अत्र एकं चित्रमस्ति। चित्रे बालकः आसन्दे उपविश्य पुस्तकं गहनतया पठति। अपरत्र एका चटका वर्तते। सा नीडस्य पार्श्वे उपविशति, तृणानि आदाय नीडस्य निर्माणे संलग्ना च अस्ति। पृष्ठसङ्ख्या 88। सुखार्थिनः कुतः विद्या, कुतः विद्यार्थिनः सुखम्। अन्वयः सुखार्थिनः विद्या कुतः भवेत्, विद्यार्थिनः सुखं कुतः भवेत्। भावार्थः यः सदैव सुखम् इच्छति, परिश्रमं न करोति, अलसः अस्ति, सः कथं विद्यां प्राप्तुं शक्नोति। अतः यः ज्ञानं लब्धुम् इच्छति स आलस्यं सुखं च त्यक्त्वा निरन्तरं विद्यार्जनं कुर्यात्। अत्र एकस्मिन् चित्रे एका बालिका पुस्तकं पठति। अपरत्र चित्रे एकः बालकः शय्यायां शेते, सः निद्रामग्नः अस्ति। गुणाः पूजास्थानं गुणीषु न च लिङ्गं न च वयः। पदच्छेदः गुणाः पूजास्थानं गुणीषु न च लिङ्गं न च वयः। अन्वयः गुणीषु गुणाः एव पूजास्थानं भवन्ति, लिङ्गं च न भवति, वयः च न भवति। भावार्थः गुणानां सर्वदा एव आदरः भवति। गुणवान् जनः पुरुषः स्त्री वा भवेत्, बालः वृद्धः वा भवेत्, सः सर्वदा पूजनीयः एव भवति। आदरस्य कृते लिङ्गम् आयुः वा महत्त्वपूर्णं न भवति। अत्र एकं चित्रमस्ति। चित्रे राजा एकस्य विद्वांसः स्वराजसभायां सम्मानं करोति, तं स्वसिंहासने उपवेशयति, तस्य नीराजनां करोति, मन्त्रिगणाः च तस्य शुश्रूषां कुर्वन्ति। पृष्ठसङ्ख्या 89। मा ब्रूहि दीनं वचः। पदच्छेदः मा ब्रूहि दीनं वचः। अन्वयः त्वं दीनं वचः मा ब्रूहि। भावार्थः समाजे सर्वविधाः जनाः भवन्ति। केचित् साहाय्यं कुर्वन्ति, केचित् केवलं विकथनं कुर्वन्ति। अतः स्वाभिमानी जनः यस्य कस्यापि पुरतः साहाय्यस्य याचनां न कुर्यात्। अत्र चित्रद्वयं वर्तते। प्रथमे चित्रे एका बालिका धनुर्विद्यायाः अभ्यासं करोति। सा स्वपादेन धनुषं धारयति। अपरत्र चित्रे एकः भिक्षुकः अस्ति, तस्य वस्त्राणि जीर्णानि जायन्ते। हस्ते स एकं पात्रं धारयति, पात्रे किञ्चित् धनमपि अस्ति। यस्तु क्रियावान् पुरुषः सः विद्वान्। पदच्छेदः यः तु क्रियावान् पुरुषः सः विद्वान्। अन्वयः यः तु क्रियावान् पुरुषः सः विद्वान् भवति। भावार्थः अर्जितस्य ज्ञानस्य जीवने आचरणेन व्यवहारे च प्रयोगेण हि मनुष्यः वास्तविकः विद्वान् भवति, न तु केवलम् अध्ययनेन। विद्या अनुकूलकर्मणा विना व्यर्था भवति, ज्ञानं भारः क्रियां विना। अत्रेकं चित्रं प्रदत्तमस्ति। रिपीट्। चित्रे एकः जनः कञ्चित् बालकान् भोजनं खादयति। पृष्ठसङ्ख्या 90। शीलं परं भूषणम्। पदच्छेदः शीलं परं भूषणम्। अन्वयः शीलं परं भूषणम् अस्ति। भावार्थः मनुष्यस्य आचरणम् एव श्रेष्ठम् आभूषणम् अस्ति। सदाचारं विना अन्ये गुणाः निरर्थकाः भवन्ति। अत्रेकं चित्रं प्रदत्तमस्ति। चित्रे राजमार्गः वर्तते। राजमार्गे यानानि सन्ति। एकः अन्धः पुरुषः राजमार्गे चलति। एकः बालकः तस्य साहाय्यं करोति। तस्य अपरे हस्ते यष्टिः अपि वर्तते। हितं मनोहारी च दुर्लभं वचः। पदच्छेदः हितं मनोहारी च दुर्लभं वचः। अन्वयः हितं मनोहारी च वचः दुर्लभं भवति। भावार्थः केचन हितकारकं वचनं वदन्ति, किन्तु तत् कठोरतया वदन्ति। केचन मनोरञ्जकं वाक्यं वदन्ति, किन्तु तत् हितकारकं न भवति।
तादृशं वचनं दुर्लभं भवति यत् हितकारकमपि स्यात् मनोरममपि स्यात्। पृष्ठसङ्ख्या 91। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। चर आचरणं कुरु आचरण करो। मे यू फॉलो इत्युक्ते इति कथने अर्थात् इट मीन्स कुतूहलं कौतुकम् उत्सुकता क्यूरियोसिटी। भाण्डागारः कोशः भण्डार ट्रेजर ट्रोव। अन्विष्यति अन्वेषणं करोति ढूंढता है सर्चिज। मृग्यते अन्विष्यते ढूंढा जाता है सर्चिज। आद्यम प्रथमम पहला फर्स्ट। धर्म साधनम येन धर्म सिद्धि भवति धर्म सिद्धि का साधन। इंस्ट्रूमेंट फॉर परफॉर्मिंग धर्म। क्षणशः क्षणे क्षणे प्रत्येक पल में एवरी मोमेंट। कणशः कणे कणे प्रत्येक कण में इन एवरी ऑब्जेक्ट एंड पार्टिकल। अर्थम वित्तम धन को वेल्थ। साधयेत संपादयेत अर्जन करना चाहिए शुड अकम्प्लिश। पणस्य नाणकस्य रुपये का ऑफ रुपी। सुखार्थिनः सुखम इच्छतः सुख चाहने वाले का। ऑफ द सीकर्स ऑफ एंजॉयमेंट। पूजा स्थानम श्रद्धा योग्यम वंदनीय वर्दी ऑफ वर्शिप। वयः अवस्था। आयुः एज। माँ न मत डू नॉट। ब्रूहि वद बोलो मे यू टेल। दीनम दैन्यम दयनीय हेल्पलेस। विकत्थनम गर्ववाणी मिथ्या आत्मप्रशंसा। बोस्टिंग क्रियावान क्रियाशीलः सक्रिय एक्शन ओरिएंटेड। शीलम आचरणम चरित्र कैरेक्टर। पृष्ठ संख्या 92। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1। अधोलिखितानि वाक्यानि पठित्वा आम् अथवा न इति वदन्तु लिखन्तु च। क किं वयं पृथिव्याः पुत्राः पुत्र्यः च स्मः रिक्तस्थानं। ख किं रत्नम् अन्विष्यति रिक्तस्थानं। ग किं शीलं श्रेष्ठम् आभूषणम् अस्ति रिक्तस्थानं। घ किं शरीरम् आद्यं धर्मसाधनं रिक्तस्थानं। ङ किं गुणाः सर्वदा एव आदरः भवति रिक्तस्थानं। च किं क्रियाशीलः एव विद्वान् भवति रिक्तस्थानं। छ किम् अस्माभिः केवलं मनोरञ्जकानि वाक्यानि वक्तव्यानि रिक्तस्थानं। ज यः सदा सुखम् इच्छति किं सः विद्यां प्राप्नोति रिक्तस्थानं। रिक्तस्थानेषु उचितं उत्तरं लिखन्तु। प्रश्न संख्या 2। पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क आद्यं धर्मसाधनं किं रिक्तस्थानं। ख कीदृशं वचः मा ब्रूहि रिक्तस्थानं। ग श्रेष्ठम् आभूषणं किम् अस्ति रिक्तस्थानं। घ सर्वेषां मनुष्याणां माता का अस्ति रिक्तस्थानं। ङ रत्नानाम् अन्वेषणं के कुर्वन्ति रिक्तस्थानं। प्रश्न संख्या 3। पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। क कः विद्वान् अस्ति रिक्तस्थानं। ख गुणेषु पूजास्थानं किं रिक्तस्थानं। ग कः विद्यां न प्राप्नोति रिक्तस्थानं। पृष्ठ संख्या 93। घ मनुष्यः विद्याम् अर्थं च कथं साधयेत् रिक्तस्थानं। ङ कीदृशं वचनं दुर्लभं रिक्तस्थानं। रिक्तस्थानेषु उचितानि उत्तराणि लिखन्तु। प्रश्न संख्या 4। रेखांकित पदानि आधृत्य प्रश्न निर्माणं कुर्वन्तु। क शीलं परं भूषणं रिक्तस्थानं। ख मनुष्यः पृथिव्याः सन्तानः अस्ति। अत्र पृथिव्या इति रेखांकितं पदमस्ति। अत्र शीलम् इति रेखांकितं पदमस्ति। ग गुणेषु लिङ्गं वयः च न महत्त्वपूर्णम्। अत्र गुणेषु इति
रेखाङ्कितं पदमस्ति अग्रे रिक्तस्थानं। घ हितकारकं मनोहारी च वचः दुर्लभं भवति। वचः इति रेखाङ्कितं पदमस्ति अग्रे रिक्तस्थानं। रिक्तस्थानेषु रेखाङ्कितपदानि आदाय प्रश्ननिर्माणं कृत्वा लिखन्तु। प्रश्नसङ्ख्या 5। पाठस्य आधारेण उदाहरणानुसारं समुचितं मेलनं कुर्वन्तु। यथा एकम् उदाहरणं प्रदत्तमस्ति। क भागे क क्षणशः कणशः साधयेत् अस्य मेलनं कृतमस्ति विद्याम् अर्थं च इति पङ्क्त्या सह। एवं प्रकारेण एकस्यां तालिकायामस्ति ख सर्वश्रेष्ठम् आभूषणं, ग रत्नं न अन्विष्यति तत्, घ आद्यं धर्मसाधनं, ङ हितकारकं मनोहारी च वचः, च पूजास्थानम्। अपरत्र तालिकायामस्ति शरीरं गुणाः दुर्लभं शीलं मृग्यते। उचितमेलनं कृत्वा अत्र लिखन्तु। प्रश्नसङ्ख्या 6। पाठात् अधोलिखितानां पदानां समानार्थकपदानि चित्वा लिखन्तु। यथा क भागे उदाहरणं प्रदत्तमस्ति सुतः, तस्य समानार्थकं पदमस्ति पुत्रः। एवं प्रकारेण ख प्रथमम् अग्रे रिक्तस्थानं, ग धनम् अग्रे रिक्तस्थानं, घ अवस्था अग्रे रिक्तस्थानं, ङ वचनम् अग्रे रिक्तस्थानं, च आचरणम् अग्रे रिक्तस्थानम्। अत्र रिक्तस्थानेषु तत्तत् पदानां समानार्थकपदानि अत्र लिखन्तु। पृष्ठसङ्ख्या 94। प्रश्नसङ्ख्या 7। उदाहरणानुसारम् अधोलिखितेषु वाक्येषु रेखाङ्कितपदानां विभक्तिं निर्दिशन्तु। यथा क भागे उदाहरणं प्रदत्तमस्ति माता भूमिः पुत्रोऽहं पृथिव्याः। अत्र पृथिव्याः रेखाङ्कितं पदमस्ति, तत्र विभक्ति अस्ति षष्ठी विभक्ति इति रिक्तस्थाने लिखितमस्ति। एवं प्रकारेण ख गुणाः पूजास्थानं, गुणिषु न च लिङ्गं न च वयः। अत्र गुणिषु इति रेखाङ्कितं पदमस्ति अग्रे रिक्तस्थानं। घ शीलं परं भूषणम्, अत्र शीलमिति रेखाङ्कितं पदमस्ति अग्रे रिक्तस्थानं। घ क्षणशः कणशश्चैव विद्याम् अर्थं च साधयेत्। अत्र विद्यामिति रेखाङ्कितं पदमस्ति अग्रे रिक्तस्थानं। ङ सुखार्थिनः कुतो विद्या कुतो विद्यार्थिनः सुखम्। अत्र विद्यार्थिनः इति रेखाङ्कितं पदमस्ति अग्रे रिक्तस्थानं। च हितं मनोहारी च दुर्लभं वचः। अत्र वचः इति रेखाङ्कितं पदमस्ति अग्रे रिक्तस्थानं। रिक्तस्थानेषु रेखाङ्कितपदानां विभक्तिं लिखन्तु। प्रश्नसङ्ख्या 8। यत्र अग्रे स्वरः अस्ति तत्र अनुस्वारस्य स्थाने म इति लिखित्वा वाक्यानि पुनः लिखन्तु। यथा क भागे उत्तरम् एकं प्रदत्तमस्ति क न रत्नम् अन्विष्यति। अस्य उत्तरमस्ति न रत्नम् अन्विष्यति। अत्र रत्नम् इत्यत्र मकारः हलन्तवर्ण अस्ति, तस्य अग्रे अन्विष्यति अकारवर्णः आगच्छति। अतएव नकारोपरि यत् अनुस्वारः आसीत् तस्य परिवर्तनं हलन्त्यम वर्णे कृतमस्ति। इत्थं प्रकारेण अन्येषाम् अपि कुर्वन्तु। ख शरीरम् आद्यं खलु धर्मसाधनम् अग्रे रिक्तस्थानं। ग वयम् अद्यतनं पाठं पठामः अग्रे रिक्तस्थानं। घ त्वम् अस्माकं गृहम् आगच्छ रिक्तस्थानं। ङ अहम् एकं प्रश्नं प्रष्टुम् इच्छामि अग्रे रिक्तस्थानं। च गुणम् अर्जयितुम् अधिकं प्रयत्नं करोतु अग्रे रिक्तस्थानम्। अत्र यत्र यत्र अनुस्वारपदमस्ति अग्रे यदि स्वरपदम् आयाति तर्हि अनुस्वारस्थाने हलन्त्यम इति योजनीयमस्ति। योग्यताविस्तरः 1. मकारलेखनं। यदि मकारात् हलन्त म परं व्यञ्जनवर्णः भवति तदा मकारस्य हलन्त म स्थाने अनुस्वारः बिन्दु लेखनीयः। यदा मकारात् हलन्त म परं स्वरवर्णः भवति तदा मकारः हलन्त म एव लेखनीयः। यथा पुस्तकं हलन्त म अन्तं पठति भविष्यति पुस्तकं क उपरि अनुस्वारः
पठति। अर्थात अग्रे यदि व्यञ्जनवर्णः अस्ति तर्हि हलन्त्य म इत्यस्य स्थाने अनुस्वार इति लेखनीयम् अस्ति। पुस्तकं हलन्त्य मकार अपठत् अग्रे स्वरवर्णः आयाति। हलन्त्य मकार इत्यस्य अग्रे स्वरवर्णः अस्ति, अतएव पुस्तकम् अपठत् इति यथावदेव तिष्ठति। 2 सूक्तिः सुधन उक्तिः शोभना धन उक्तिः सूक्तिः इति कथ्यते। एतासु सूक्तिषु जीवनमूल्यानि सन्निहितानि भवन्ति। एताः सूक्तयः अस्मान् जीवने उन्नत्यर्थं प्रेरयन्ति। संस्कृतसाहित्यम् एताभिः सूक्तिभिः परिपूर्णम् अस्ति। पृष्ठसङ्ख्या 95। 3 अत्र एताः सूक्तयः विविधेभ्यः ग्रन्थेभ्यः सङ्गृहीताः। तेषां ग्रन्थानां संक्षिप्तः परिचयः अत्र दीयते। प्रथमम् अथर्ववेदः। अथर्ववेदः 4 वेदेषु अन्यतमः अस्ति। अस्मिन् विविधाः स्तुतयः अर्थशास्त्रं, चिकित्साशास्त्रं, तन्त्रविद्या, विज्ञानं, दर्शनं च वर्णितमस्ति। 2 कुमारसम्भवम्। महाकविः कालिदासः अस्य ग्रन्थस्य रचयिता। कुमारसम्भवे शिवपार्वत्योः विवाहस्य, कुमारस्य कार्तिकेयस्य च जन्मनः कथा वर्णिता अस्ति। 3 पञ्चतन्त्रम्। अस्य नीतिग्रन्थस्य लेखकः विष्णुशर्मा अस्ति। अस्मिन् ग्रन्थे 5 प्रकारकाणि सन्ति, यत्र पशुपक्षिणां कथामाध्यमेन नैतिकशिक्षा प्रदत्ता। 4 उत्तररामचरितम्। संस्कृतनाटकेषु सुप्रसिद्धस्य अस्य नाटकस्य रचयिता महाकविः भवभूति अस्ति। अस्मिन् नाटके भगवतः श्रीरामस्य राज्याभिषेकोत्तरस्य जीवनस्य चरितं वर्णितमस्ति। 5 नीतिशतकम्। उज्जयिन्याः नृपः भर्तृहरिः संस्कृतस्य महान् कविः आसीत्। सः 3 शतककाव्यानि रचितवान्। तेन रचितं नीतिशतकं नीतिशास्त्रस्य प्रसिद्धः ग्रन्थः अस्ति। 6 किरातार्जुनीयम्। संस्कृतकाव्यपरम्परायां किरातार्जुनीयम् इति विशिष्टं महाकाव्यम् अस्ति। सुप्रसिद्धः महाकविः भारविः अस्य लेखकः अस्ति। अस्मिन् ग्रन्थे किरातवेषधारिणः शिवस्य, अर्जुनस्य च कथा वर्णिता अस्ति। परियोजनाकार्यम् एकम् अन्तर्जालस्य अर्थात् इंटरनेट् साहाय्येन एतादृशीनां प्रेरणादायकानां दशानां सूक्तीनां सङ्ग्रहणं कृत्वा भित्तिपत्रम् एकं रचयन्तु। 2 स्वमातृभाषायां प्रसिद्धाः कतिचन सूक्तीः लिखन्तु। 3 एताः सूक्तीः पठित्वा भवतां मानसिकः विचारः उत्पद्यते इति स्वभाषया लिखन्तु। कार्यकलापः एताः सूक्तिः कण्ठस्थीकृत्य कक्षायां श्रावयन्तु इति 8मः पाठः समाप्तः। सद्यः भवन्तः शृण्वन्तः 7मी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं। ध्वन्याङ्कनं वीरेन्द्र रावत। वाचनस्वरः डॉ चंचल झा। निर्माणसहयोगिनः कुसुमलता। निर्देशनं निर्माणं च विमलेश चौधरी। प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः 7मी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं। ध्वन्याङ्कनं वीरेन्द्र रावत। वाचनस्वरः डॉ चंचल झा। निर्माणसहयोगिनः कुसुमलता। निर्देशनं निर्माणं च विमलेश चौधरी। प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।